चतुरः वृद्धः। ग्रीस् देशस्य कस्मिंश्चित् ग्रामे सपत्नीकः कश्चन वृद्धः निवसति स्म। कदाचित् सः पत्नीम् उक्तवान्, अये, किञ्चित् धनम् आवश्यकम् अस्ति, अतः भवती गृहे स्थितां धेनुं नीत्वा विक्रीय आगच्छतु। अहम् एव गच्छेयम्, किन्तु किं करवाणि, मम पादौ व्रणितौ स्तः इति। वृद्धा धेन्मासः साप्ताहिकवाणिज्यस्थलं प्रति प्रस्थितवती। त्रयः वञ्चकाः दूरात् एव तां दृष्टवन्तः। एषा वृद्धा विक्रयणार्थं धेनुं नयन्ती अस्ति। वञ्चनाम् आश्रित्य अल्पमूल्येन सा धेनुः क्रेतव्या इति चिन्तयन्तः ते तदर्थम् एकम् उपायम् अपि चिन्तितवन्तः। कश्चन वञ्चकः वृद्धायाः समीपं गत्वा, एषा अजा किं विक्रयणार्थं नीयते? किं मूल्यम् एतस्याः? इति पृष्टवान्। किं भवान् क्षीणदृष्टिः? धेनुः अजा इति उच्यते खलु भवता? इति कोपेन उक्तवती वृद्धा। तदा वञ्चकः, अम्बा, भवत्याः भ्रान्तिः, एषा तु अजा एव। 30 रूप्यकाणि दास्यामि, एतत् मह्यं ददातु भवती इति उक्तवान्। वृद्धा हस्तस्थेन दण्डेन तं प्रहृत्य अग्रे गतवती। किञ्चित् दूरं यदा गतं तदा अपरः वञ्चकः तस्याः समीपम् आगत्य, कुत्र गमनं भवत्याः इति पृष्टवान्। साप्ताहिकवाणिज्ये एतां विक्रेतुं नगरं गच्छन्ती अस्मि इति उक्तवती वृद्धा। 25 रूप्यकैः अहम् एतां क्रीणामि, मह्यं ददातु एताम् इति उक्तवान् सः वञ्चकः। किं बुद्धिः नष्टा भवतः? उत्तमा एषा धेनुः अजामूल्येन विक्रेतव्या वा मया इति पृष्टवती वृद्धा। तदा सः वञ्चकः आश्चर्यं प्रकटयन्, वयसः कारणतः भवती क्षीणदृष्टिः अस्ति, अतः एव अजां धेनुं मन्यते भवती इति उक्तवान्। अस्तु नाम, मम क्षीणदृष्टिता इति उक्त्वा अग्रे गतवती वृद्धा। गमनसमये तस्याः मनसि विचारः आगतः, मया धेनुः दीयमाना अस्ति, किन्तु सर्वे ताम् अजां वदन्तः सन्ति खलु इति। एवं चिन्तयन्ती सा यदा गच्छन्ती आसीत् तदा तृतीयः वञ्चकः तस्याः अभिमुखम् आगतः। अम्बा, एषा अजा किं विक्रयणार्थं नीयते? अहम् एतां 20 रूप्यकैः क्रेतुम् इच्छामि इति उक्तवान्। भवान् अपि वदति खलु एषा अजा एव इति। का एषा मया? मया तु धेनुं गृहीत्वा प्रस्थितम् इति उक्तवती वृद्धा। भवती भ्रान्ता, एताम् अजां 20 रूप्यकैः विक्रीय सुखेन गृहं गच्छतु भवती इति उक्तवान् सः वञ्चकः। इतः पूर्वम् एकः 30 रूप्यकैः, अपरः 25 रूप्यकैः च एतां क्रेतुं सिद्धः आसीत्। मया निराकृतिः प्रदर्शिता। एवं स्थिते भवते 20 रूप्यकैः कथं वा विक्रेतुं शक्येत? 30 रूप्यकाणि वा ददातु इति उक्तवती वृद्धा। वस्तुतः एतस्याः मूल्यं 30 रूप्यकात्मकं न, तथापि वृद्धायां भवत्यां व्यथां जनयितुम् अनिच्छन् अहं तावत् धनं ददामि इति उक्त्वा 30 रूप्यकाणि दत्त्वा धेनुं स्वीकृत्य ततः निर्गतवान्। वृद्धा धेनुम् अजामूल्येन विक्रीय गृहं गत्वा पतिं प्रवृत्तं समग्रं निवेदितवती। सर्वं श्रुत्वा वृद्धः, एतत् सर्वं पार्श्वग्रामवासिनः धूर्तत्रयस्य एव कार्यम् इति विचिन्त्य पत्नीम् उद्दिश्य, यत् प्रवृत्तं तद्विषये अलं चिन्तया, अग्रे यत् करणीयं तद् अहं करिष्यामि इति उक्तवान्। ततः वृद्धः बहिः गत्वा समानकारकौ उभौ शशौ गृहीत्वा आनीतवान्। एकं शशं
गृहे पटिकायां संस्थाप्य अपरेण युक्तां पेटिकां नयन् पत्नीम् उद्दिश्य, आये, अद्य अस्मद्गृहं प्रति अतिथयः आगमिष्यन्ति, अतः पोलिकां, पायसं, चित्रान्नं च सज्जीकरोतु। गृहम् आगतः अहं कः पाकः इति यदा पृच्छामि, तदा शशेन यथा सूचितं तथैव सर्वं सज्जीकृतम् इति वदतु इति उक्त्वा ततः निर्गतवान्। यदा वृद्धः पार्श्वग्रामसमीपं गतवान्, तदा सुरापणस्य पुरतः तेन त्रयः ते धूर्ताः दृष्टाः। वृद्धं दृष्ट्वा ते उपहासमिश्रितेन स्वरेण, किं रे वृद्ध, भवतः पत्नी अजाधेन्वोः भेदम् अपि न जानाति खलु इति उक्तवन्तः। आम्, सा मन्दमतिः, व्यवहारे सर्वथा अनिपुणा, किन्तु पाके तु नितरां चतुरा इति उक्तवान् वृद्धः। तत्त्वा जानाति खलु सा इति उक्तवान् अपरः धूर्तः। वृद्धः क्षणकालं चिन्ताम् अभिनीय, अद्य कः पाकः कारणीयः, पायसं, पोलिकां, चित्रान्नं च कारयामि इति स्वगतम् उच्चस्वरेण उक्त्वा पेटिकास्थं शशं हस्तेन गृहीत्वा, वत्स, गृहं गत्वा अम्बां वदतु यत् अद्य पायसं, पोलिका, चित्रान्नं च सज्जीकरणीयम् इति उक्त्वा तं त्यक्तवान्। शशः उत्प्लुत्य धावन् ततः अदृश्यः जातः। विचित्रं खलु एतत्, एषः शशः वस्तुतः अपि गृहं गत्वा भवता उक्तं सर्वं भवतः पत्नीं वदति किम् इति पृष्टवन्तः ते धूर्ताः। अथ किम्, आबाल्यात् पोषितः अस्ति एषः, यदि मम वचने भवताम् अविश्वासः, तर्हि भवन्तः मया सह मद्गृहम् आगत्य परीक्षां कुर्वन्तु। भवतां भोजनम् अपि मम गृहे भवतु इति उक्तवान् वृद्धः। त्रयः अपि धूर्ताः तम् अनुसृतवन्तः। गृहं प्राप्तवान् वृद्धः पत्नीं पृष्टवान्, अद्य कः पाकः इति। शशेन यत् सूचितं तत् सर्वं कृतवती अस्मि इति उक्तवती वृद्धा। चत्वारः अपि भोजनार्थम् उपविष्टवन्तः। भोजने पायसं, पोलिका, चित्रान्नं च आसीत्। एतद् दृष्ट्वा ते धूर्ताः आश्चर्येण परस्परं पश्यन्तः समालोचनं कृतवन्तः। ततः एतं शशम् अस्माभ्यं ददातु योग्यं मूल्येन इति ते उक्तवन्तः। एतस्य विक्रयणं सर्वथा न शक्यते तत् इति उक्तवान् वृद्धः। अधिकमूल्यं दद्मः इति उक्तवन्तः धूर्ताः। तथापि शशस्य विक्रयणं निराकृतवान् वृद्धः। अन्ते धूर्ताः उक्तवन्तः, 10,000 रूप्यकाणि दद्मः इति। ते तावत् अनुरोधेन वदन्तः सन्ति, तथापि भवान् किमर्थमेतस्य विक्रयणं न अङ्गीकरोति? धनस्य आवश्यकता तु अस्ति एव अस्माकम् इति उक्तवती वृद्धा। धेनुः इव शशः अपि यदि रूपपरिवर्तनं प्राप्नुयात् तर्हि का गतिः स्यात् इति उक्तवान् वृद्धः। तथा न भविष्यति कदापि इति उक्तवान् एकः धूर्तः। ततः वृद्धः 10,000 रूप्यकाणि स्वीकृत्य शशं विक्रीतवान्। धूर्ताः शशपेटिकां गृहीत्वा ततः निर्गतवन्तः। ग्रामं गच्छन्तः ते, अद्य अस्माकं गृहेषु कीदृशः पाकः भवेत् इति एतद्द्वारा इदानीम् एव वार्तां प्रेषयाम इति निश्चित्य स्वस्य अपेक्षाम् उक्त्वा शशं त्यक्तवन्तः। शशः क्षणाभ्यन्तरे अदृश्यतां गतः। त्रयः अपि गृहं गताः। शशद्वारा प्रेषिता वार्ता गृहं प्रति न आगता इति यदा ज्ञातं, तदा ते निर्णीतवन्तः यत् वृद्धः अस्मान् वञ्चितवान् इति। अतः ते वृद्धस्य गृहं गत्वा कठोरशब्दैः तं निन्दितवन्तः। सर्वं शान्ततया श्रुत्वा वृद्धः पृष्टवान्,
प्रेषणात् पूर्वं भवन्तः शशस्य आमर्षणं कृतवन्तः वा इति न इति उक्तवन्तः धूर्ताः। अतः एव शशः वायुरूपेण परिवर्तितः जातः इति उक्तवान् वृद्धः। शशः कथं वा वायुरूपेण परिवर्तेत इति पृष्टवन्तः ते धूर्ताः। महाकारिकाधेनुः एव अजारूपेण यदि परिवर्तेत तर्हि शशः वायुरूपेण कथं वा न परिवर्तेत इति पृष्टवान् वृद्धः। प्रतीकारसाधनार्थम् एव वृद्धः एतत् सर्वं कृतवान् अस्ति इति जानन्तः ते धूर्ताः मौनेन ततः निर्गतवन्तः। कथा समाप्ता।